हरि ओम भद्रं कर्णेभ्यः शृणुयाम देवा भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाङ्गुसस्तनूभिर्व्यशेमहि देवहितञ्जदायुः। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। अस्य ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजं हृल्लेखाशक्तिः वियदादिसर्गसंयुक्तमकीलकम् चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। षट् स्वरारूढेन बीजेन षडङ्गरक्ताम्बुजसंस्थितम् सप्ताश्वरथिनं हिरण्यवर्णम् चतुर्भुजम् पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्थस्थूखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यक्यः पर्जन्युन्न आत्मा नमस्त आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षं अथर्वासि त्वमेव सर्वं छन्दोऽसि। आदित्यद्वायुर्जायते आदित्यद्भूमिर्जायते आदित्यदापो जायन्ते आदित्यज्योतिर्जायते आदित्यद्व्योमदिशो जायन्ते आदित्यद्देवा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति असावादित्यो ब्रह्म। आदित्यो अन्तःकरण मनोबुद्धिचित्ताहङ्कारः। आदित्यो वैव्यानः समानो दानो अपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुर्सनग्राणाः। आदित्यो वै शब्द स्पर्श रूप रसगन्धाः। आदित्यो वै वचनाद् नागमन विसर्गानन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे मृत्योर्मा पाहि ब्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चत्तत्सविता पुरस्तत्सवित्वरत्तत्सविता दरत्तत् सविता नः सुवतु सर्वतातिं सवितानोरासतां दीर्घमायुः। ॐ इत्येकाक्षरं ब्रह्म गृणे ऋति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि। एतस्य वै सूर्यस्यष्टक्षरो मनोः यः सदाहर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति
अभक्ष्या भक्षणात्पूतो भवति, पतितसंभाषणात्पूतो भवति, असत्संभाषणात्पूतो भवति, मध्याह्ने सूर्यभिमुखः पठेत् सद्योत्पन्न पञ्च महापातकात् प्रमुच्यते, सैषा सावित्रिविद्यान् किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतं महाभागः प्रातः पठति स भाग्यवान् जायते, पशून् विन्दति, वेदार्थं लभते, त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति, स महामृत्युं तरति। य एवं वेद इत्युपनिषद। हरिः ॐ मा भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षवीर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवाङ्गुसस्तनुभिर्व्यशेमहि देवहितं जदायुः। ॐ शान्तिः शान्तिः शान्तिः।